हरिः ॐ ॐ श्रीगुरुभ्यो नमः हरिः ॐ नमः सर्वेभ्यः सर्वेषां हार्दं स्वागतम् आदौ प्रार्थनां कुर्मः अजन्निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम गुरुरेव गतेर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकां वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः धन्यवादः सर्वेभ्यः अद्य वयं पञ्चविंशतितमः श्लोकं पठामः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः महाप्राण लभ ब्रह्म ऋषयः अत्र किम् अस्ति विसर्गानन्तरं क्ष अस्ति अतः संपूर्ण विसर्गं वक्तव्यं छ महाप्राण चिन्नद्वै अत्र द्वै अत्र द्वित्वमस्ति धा महाप्राण भू महाप्राण अत्र पदच्छेदः एवमस्ति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैदाः यतात्मानः सर्वभूतहिते रताः एवमस्ति अनन्तरम् अन्वयः एवमस्ति अत्र क्षीणकल्मषाः छिन्नद्वैदाः ओके क्षीणकल्मषाः छिन्नद्वैदाः यतात्मानः सर्वभूतहिते रताः ऋषयः ब्रह्मनिर्वाणं लभन्ते इत्येव अन्वयमस्ति अस्तु पदार्थः एवमस्ति अत्र क्षीणकल्मषाः अत्र नष्टपापाः इति छिन्नद्वैदाः इत्युक्ते अत्र अपगतसंशयाः इति यतात्मानः जितेन्द्रियाः इति सर्वभूतहिते सर्वभूतसुखे इति रताः आसक्ताः ऋषयः अत्र मुनयः इति ऋषयः इत्युक्ते ब्रह्मनिर्वाणं मोक्षं लभन्ते प्राप्नुवन्ति इत्येव अर्थं भवति अत्र तात्पर्यम् एवमस्ति अत्र लभन्ते ब्रह्मनिर्वाणं मोक्षं ऋषयः सम्यक्दर्शिनः अत्र सन्न्यासिनः क्षीणकल्मषाः क्षीणपापाः निर्दोषाः छिन्नद्वैधाः छिन्नसंशयाः यतात्मानः संयतेन्द्रियाः सर्वभूतहिते रताः सर्वेषां भूतानां हिते अनुकूल्ये रताः अहिंसका इत्यर्थः अत्र भवति अनन्तरम् अत्र येषां पापानि विनष्टानि सन्ति संशयाः च विनष्टाः अनन्तरं चित्तं च नियन्त्रितमस्ति ये सर्वभूतानां हिते रताः सन्ति ते ब्रह्मवेत्तारः ऋषयः मोक्षं प्राप्नुवन्ति इत्येव भवति
सो इदानीं श्लोकः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः। आनन्दवल्ली भगिनी। राम राम भगिनी। लभन्ते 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 ब्रह्मनिर्वाणं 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 ऋषयः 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 क्षीणकल्मषाः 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 छिन्नद्वैधाः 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 यतात्मानः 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 सर्वभूतहिते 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 रताः। रताः। लभन्ते ब्रह्मनिर्वाणं लभन्ते ब्रह्मनिर्वाणं लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः छिन्नद्वैधा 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 यतात्मानः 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 सर्वभूतहिते रताः। सर्वभूतहिते रताः सर्वभूतहिते रताः। लभन्ते ब्रह्मनिर्वाणं लभन्ते ब्रह्मनिर्वाणं लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः छिन्नद्वैधा यतात्मानः छिन्नद्वैधा चापि महाप्राणम् छिन्न छिन्नद्वैधा यतात्मानः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः सर्वभूतहिते रताः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणं लभन्ते ब्रह्मनिर्वाणं लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः छिन्नद्वैधा यतात्मानः छिन्नद्वैता यतात्मानः सर्वभूतहिते रताः सर्वभूतहिते रताः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधाम यतात्मानः सर्वभूतहिते रताः। मंजुला भगिनी।
लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रथाः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रथाः अत्र महाप्राण नास्ति रताः अल्पप्राण ओन्लि ओके सर्वभूतहिते रताः सम्यक् लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः यतात्मानः सर्वभूतहिते रताः लभन्ते हकार लभन्ते महाप्राणं लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः अत्र किं वदति ऋषयः क्षीणकल्मषाः सम्यक् ऋषयः क्षीणकल्मषाः अस्तु ऋषयः सम्पूर्ण हकार ऋषयः क्षीणकल्मषाः कल्मषाः छिन्नद्वैधा यतात्मानः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः सम्यक् धन्यवादः देविका राजसिंहं भगिनी लभन्ते लभन्ते ब्रह्मनिर्वाणम् ऋषयः न किं वदति अत्र ऋषयः सम्पूर्ण विसर्ग किञ्चित् अवगमनं लभन्ते ब्रह्मनिर्वाणम् ऋषयः भगिनी अत्र जिह्वामूल्य नास्ति ऋषयः सम्पूर्ण अत्र विसर्गानन्तर क्ष आगच्छति चेत् सम्पूर्ण विसर्गं वक्तव्यम् ऋषयः एवम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः श्लोकः कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् ध महाप्राण यतीनाय अनुस्वारानन्तरं यकार अस्ति अतः यकारपरसवर्णः अभि महाप्राणं किमपि नास्ति अत्र इदानीं पदच्छेदः एवम् अस्ति अत्र कामक्रोधवियुक्तानां समस्तपदमस्ति कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितः
ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् इत्येव। अनन्तरम् अन्वयः एवम् अस्ति अत्र कामक्रोधवियुक्तानां यतचेतसां विदितात्मनां यतीनां ब्रह्मनिर्वाणम् अभितः वर्तते। एवमेवम् अस्ति। अस्ति यत् एवमस्ति अत्र पदार्थः कामक्रोधवियुक्तानाम् इत्युक्ते अत्र रागद्वेषरहितानाम् इति अर्थः भवति। रागद्वेष रहितानाम् इति यतचेतसाम् इत्युक्ते अत्र नियतबुद्धीनाम् इति भवति। अनन्तरं विदितात्मानाम् इत्युक्ते आत्मज्ञानाम् इति भवति। यतीनाम् अत्र सन्न्यासीनाम् इति भवति। ब्रह्मनिर्वाणम् अत्र मोक्षः, अभितः अत्र सर्वतः इति वर्तते, विद्यते इत्येव। अनन्तरम् अत्र तात्पर्यम् एवमस्ति अत्र कामक्रोधवियुक्तानाम् अत्र कामश्च क्रोधश्च कामक्रोधौ ताभ्याम् इति वियुक्तानां यतीनाम् अत्र सन्न्यासीनाम् इति अर्थः यतीनाम् अत्र। अनन्तरं यतचेतसाम् अत्र संयतान्तकरणानाम् इति अभितः अत्र उभयतः जीविताम् अत्र मृतानां च ब्रह्मनिर्वाणं मोक्षः वर्तते। विदितात्मानां विदितः ज्ञातः आत्मा विदितात्मा इति येषां ते विदितात्मानः तेषाम् इति भवति, विदितात्मानाम् इति भवति। सम्यक् दर्शिनम् इत्यर्थः भवति अत्र। सम्यक् दर्शनं निष्ठानाम् अत्र सन्न्यासिनाम् अत्र सद्यः मुक्तिः उक्ता इत्येव। अत्र कर्मयोगश्च ईश्वरार्पित सर्वभावेन ईश्वरे ब्रह्मणि आधाय क्रियमाणः। अत्र सत्वशुद्धि ज्ञानप्राप्ति सर्वकर्मसन्न्यास अत्र क्रमेण मोक्षाय इति भगवान् पदे पदे अब्रवीत् इति वक्षति च। अनन्तरम् अत्र अथ इदानीं ध्यानयोगं सम्यक् दर्शनस्य अन्तरङ्गं विस्तरेण वक्ष्यामि इति तस्य सूत्रस्थानीयान् श्लोकान् उपदिशति स्म अत्र। अनन्तरम् अत्र कामक्रोधाभ्यां वियुक्तानां अंतःकरणानां विदितात्मानां सन्न्यासीनां जीवितां मृतानां चेति उभयतः अपि मोक्षः वर्तते इत्येव अर्थं भवति अत्र। इदानीं श्लोकः कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। कविता भगिनी। राम राम भगिनी। कामक्रोधवियुक्तानां यतीनां यतचेतसां अभितः ब्रह्मनिर्वाणं वर्तते विदितात्मनां। कामक्रोधवियुक्तानां यतीनायतचेतसां अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां कामक्रोधवियुक्तानां यतीनायतचेतसां अभितो ब्रह्मनिर्वाणं
अभितो ब्रह्मनिर्वाणम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम् वर्तते विदितात्मनां वर्तते विदितात्मनां कामक्रोधवियुक्तानाम् कामक्रोधवियुक्तानां कामक्रोधवियुक्तानां यतीनायतचेतसाम् यतीनायतचेतसां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणम् अभितो ब्रह्मनिर्वाणम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम् वर्तते विदितात्मनां वर्तते विदितात्मनां कामक्रोधवियुक्तानाम् यतीनायतचेतसाम् कामक्रोधवियुक्तानां यतीनायतचेतसां कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् उमा पाटिल भगिनी उमा पाटिल भगिनी कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् गुरुमूर्ति महोदय कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् सरसिजा सुरेश भगिनी कामक्रोधवियुक्तानां यतचेतसाम् अभितो ब्रह्मनिर्वाणं भगिनि वर्त- महाप्राणता नास्ति अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् शिवा मुत्तुस्वामी महोदय Yes, madam. कामक्रोधवियुक्तानां यतीनायतचेतसाम् दीर्घमस्ति यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणम् अभितो महाप्राणम्
अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। अस्तु, अग्रिमश्लोकः कामक्रोधवियुक्तानां भगिनी अनन्तरं वदतु। स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः। अत्र स्पर्शान् कृत्वा न कृत्वा बाह्या हा या द्वयमस्ति। चक्षु क्ष उकार चक्षु अत्र शकार चकार ऐकार चक्षुश्चै श्चै भवति शकारापि अत्र चकार द्वयमपि अस्ति अग्रे ऐ अपि अस्ति अत्र चक्षुश्चै इति वक्तव्यम्। अत्र भ्रू महाप्राण भ्रुवोः इति नासाभ्य अत्र महाप्राणं किमपि नास्ति अत्र। अनन्तरं यतेन्द्रिय बुद्धिः महाप्राणः मुनिर्मो मोक्ष छ भ महाप्राणं क्रोधः महाप्राणम्। अत्र विसर्गस्य अनन्तरं सकार अस्ति अतः विसर्गस्य सकार भवति अतः यः सदा इति भवति मिलित्वा अस्ति द्वयमपि। अस्तु इदानीं पदच्छेदः एवमस्ति अत्र स्पर्शान् कृत्वा बहिः बाह्यान् चक्षुः च एव अन्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ एतत् समस्तपदमस्ति। अनन्तरं यतेन्द्रियमनोबुद्धिः एतदपि समस्तपदं मुनिः मोक्षपरायणः इत्येव विगतेच्छाभयक्रोधः तदपि समस्तपदं यः सदा मुक्तः एव सः इत्येव भवति पदच्छेदः। अनन्तरम् अन्वयः एवमस्ति अत्र मिलित्वा अस्ति अत्र यः स्पर्शान् बाह्यान् बहिः कृत्वा तत्र अत्रापि वक्तुं शक्यते बहिः कृत्वा चक्षुः च एव भ्रुवोः अन्तरे कृत्वा नासाभ्यन्तरचारिणौ प्राणापानौ समौ कृत्वा यतेन्द्रियमनोबुद्धिः मोक्षपरायणः क्षम्यतां मोक्षपरायणः विगतेच्छा भयक्रोधः मुनिः अत्र वर्तते इति सः सदा मुक्तः एव इत्येव अन्वयः भवति। एकवारं यः स्पर्शान् बाह्यान् बहिः कृत्वा चक्षुः च एव भ्रुवोः अन्तरे कृत्वा नासाभ्यन्तरचारिणौ प्राणापानौ समौ कृत्वा यतेन्द्रियमनोबुद्धिः मोक्षपरायणः विगतेच्छा भयक्रोधः मुनिः वर्तते सः सदा मुक्तः एव इत्येव भवति। तात्पर्यं यः सर्वानपि इन्द्रियार्थान् बहिरेव कृत्वा तान् अविचिन्त्य इति भवति दृष्टिं भ्रुवोः मध्ये संस्थाप्य नासिकायां सञ्चरन्तौ प्राणापानौ समौ कृत्वा इन्द्रियाणि मनः बुद्धिं च नियन्त्र्य मोक्षपरायणः भवति। यः च इच्छाभयक्रोध
क्रोधादिरहितः अस्ति सः सदा मुक्तः एवेति निर्णयः अत्र अस्ति इति अनन्तरम् अत्र स्पर्शान् अत्र शब्दादीन् कृत्वा बहिः बाह्यान् श्रोत्रादिद्वारेण अन्तः बुद्धौ प्रवेशिताः शब्दादयः विषयाः तान् इति अचिन्तयतः शब्दादयः बाह्य बहिरेव कृताः भवन्ति तान् एवं बहिः कृत्वा चक्षुश्चैव अन्तरे भ्रुवोः कृत्वा इति अनुषज्यते इत्यत्र अनन्तरं तथा प्राणापानौ नासाभ्यन्तरचारिणौ समौ कृत्वा यतेन्द्रियमनोबुद्धिः यतानि संयतानि इन्द्रियाणि मनः बुद्धिश्च यस्य सः यतेन्द्रियमनोबुद्धिः इत्येव भवति अनन्तरं मननात् मुनिः सन्न्यासी अत्र मोक्षपरायणः एवं देहसंस्थानात् मोक्षपरायणः मोक्ष एव परम् अयनं परागतिः यस्य सः अयं मोक्षपरायणः मुनिः भवेत् इत्येव अनन्तरं विगतेच्छा भयक्रोधः इच्छा च भयञ्च क्रोधश्च इति इच्छा भयक्रोधाः ते विगताः यस्मात् सः विगतेच्छ भयक्रोधः यः एवं वर्तते सदा सन्न्यासी मुक्त एव सः न तस्य मोक्षमान्यः कर्तव्यः अस्ति इति भवति एवं समाहितचित्तेन किं विज्ञेयम् इति अत्र उच्यते अस्तु इदानीं स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ KS रेवती भगिनी राम राम स्पर्शान् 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 कृत्वा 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 बहिः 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 बाह्यान् बाह्यान् बाह्यां चक्षुः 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 च एव अन्तरे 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 भ्रुवोः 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 प्राणापानौ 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 समौ समौ कृत्वा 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 नासाभ्यन्तरचारिणौ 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 वक्तव्यं नासाभ्यन्तरचारिणौ नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा स्पर्शान् कृत्वा बहिर्बाह्यान् बहिर्बाह्यान् चक्षुश्चैवान्तरे चक्षुश्चैवान्तरे चकार द्वयं चक्षुश्चैवान्तरे चक्षुश्चैवान्तरे भ्रुवोः वदतु चक्षुश्चैवान्तरे भ्रुवोः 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 प्राणापानौ प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ नासाभ्यन्तरचारिणौ एवं न नासाभ्यन्तरचारिणौ एवम् नासाभ्यन्तरचारिणौ सम्यक् स्पर्शान् कृत्वा बहिर्बाह्यान्
स्पर्शान् कृत्वा बहिर्बाह्यान् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे सावधानेन भ्रुवोः वदतु सावधानेन चक्षुश्चैवान्तरे चक्षुश्चैवान्तरे भ्रुवो हो चक्षुश् सर्ग ओके चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् सर्वान् कृत्वा स्पर्श स्पर्शान् कृत्वा बहिर्बाह्यान् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ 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 स्पर्शान् वदतु स्पर्शान् कृत्वा बहिर्बाह्यान् नास्ति चक्षु चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ सम्यक् One more time, madam. मास्तु सम्यक् उक्तवती किल Okay. राजलक्ष्मी भगिनी स्पर्शान् कृत्वा बहिर्बाह्यान् स्लोलि वदतु भगिनि स्पर्शान् कृत्वा बहिर्बाह्यान् बाह्यान् स्लोलि चक्षुश्चैवान्तरभ्रुवोः भगिनि चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे भ्रुवोः प्रणम् प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ महाप्राणमस्ति नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे सक्सु इति अस्ति वा पदं चक्षुष् नास्ति चक्षुश्चैवान्तरे भ्रुवोः आन्तरे नास्ति वान्तरे तकार चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा समौ कृत्वा नासाभ्यन्तरचारिणौ
नासाभ्यन्तरशरीर नासाभ्यन्तरसारिणौ भगिनि किम् अस्ति अत्र? नासाभ्यन्तरचारिणौ सम्यक् नास्ति, प्राक्टिस् करोतु। विजया भगिनी स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरकारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरकारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ। अग्रिमश्लोकः। मुरली महोदय। यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः। ओके, यतेन्द्रियमनो बुद्धिः। महोदय। मुरली महोदय। यतेन्द्रियमनोबुद्धिः यतेन्द्रियमनोबुद्धिः मुनिः मोक्षपरायणः विगतेच्छाभयक्रोधः विगतेच्छाभयक्रोधः यः सदा मुक्तः एव सः यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः विगतेच्छा नास्ति, विगतः विगतेच्छा विगतेच्छाभयक्रोधः अत्र दकार नास्ति, तकार अस्ति। विगतेच्छा इति। विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः
विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यः सदा मुक्त एव सः यः सदा मुक्त एव सः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः विगतेच्छाभयक्रोधः यः सदा युक्त एव सः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः उमा मुरली भगिनी यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः पद्मा रंगस्वामी भगिनी यतेन्द्रिय बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः गीता अण्णादुरै भगिनी गीता अण्णादुरै भगिनी ओके हरिणीप्रिया शिवरामन भगिनी यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः अग्रिमश्लोकः भोक्तारैर्यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति भोक्तारैर्यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति अत्र भूमः प्रणम् अनुस्वरानन्तरं यकार अस्ति अथ परस्वरण यकार यज्ञ तपसा महेश्व शकार वकार महेश्वरं सुहृ हकार अस्ति अत्र अधः अत्र ऋकार अपि अस्ति सुहृदम् इत्येव भवति भूमः प्रणं ज्ञात्वा शान्ति मृच्छ एवं भवति अत्र पदच्छेदः एवम् अस्ति अत्र भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं रुच्छति इत्येव भवति अनन्तरम् अन्वयः एवम् अस्ति अत्र यज्ञतपसां भोक्तारं सर्वलोकमहेश्वरं सर्वभूतानां सुहृदं मां ज्ञात्वा शान्तिं रुच्छति अत्र यज्ञतपसां भोक्तारं सर्वलोकमहेश्वरं सर्वभूतानां सुहृदं मां ज्ञात्वा शान्तिं रुच्छति इत्येव अस्ति अनन्तरं पदार्थः
यज्ञतपसाम् अत्र यज्ञानां तपसां च इत्येव भवति यज्ञतपसाम् अनन्तरं भोक्तारं पालकं सर्वलोकमहेश्वरं सकलभुवननाथं सर्वभूतानां सकलप्राणिनां सुहृदं मित्रं मामेव ज्ञात्वा विदित्वा शान्तिं मोक्षं ऋच्छति विन्दति इत्येव भवति तात्पर्यं सः अयं मुनिः भगवन्तं मां यज्ञतपसां पालकं सर्वलोकानां महेश्वरं सर्वभूतानां मित्रं च ज्ञात्वा मोक्षं प्राप्नोति इत्येव अस्ति। अनन्तरम् अत्र भोक्तारम् इत्युक्ते अत्र भोक्तारं यज्ञतपसां अत्र यज्ञानां तपसां च कर्तृरूपेण देवतारूपेण च इत्येव अत्र सर्वलोकमहेश्वरं सर्वेषां लोकानां महान्तम् ईश्वरम् इत्येव भवति अत्र सर्वलोकमहेश्वरम् इति। सुहृदं सर्वभूतानां सर्वभूतानाम् इत्युक्ते अनन्तरं प्रत्युपकार निरपेक्षतया उपकारिणं सर्वभूतानां हृदयेशयं सर्वकर्मफलाध्यक्षम् अनन्तरं सर्वप्रत्यय साक्षिणं मां नारायणं ज्ञात्वा शान्तिं सर्वसंसारो उपरतिं संसारः उपरतिं ऋच्छति प्राप्नोति इत्येव अर्थं भवति अत्र मोक्षं प्राप्नोति इत्येव अर्थः अत्र एतद् यः जानाति ते एव शान्तिं प्राप्नोति इत्येव अत्र भवति। अस्तु इदानीं भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति। राम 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 भोक्तारं भोक्तारं यज्ञतपसां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति नास्ति ऋ स्वर ऋच्छति अत्र शान्तिम् अत्र मकारात् गच्छति अन्य अत्र ऋच्छति शान्तिं ऋच्छति इत्येव शान्तिं ऋच्छति ऋच्छति इत्येव भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति भोक्तारै यज्ञतपसां
सर्वलोकमहेश्वरम् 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 सुहृदं सर्वभूतानां सुहृदं सर्वभूतानां सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ज्ञात्वा मां शान्तिमृच्छति ज्ञात्वा मां शान्तिमृच्छति भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरम् भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरम् भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु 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 उपनिषत्सु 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 षण्मुखश उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां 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 योगशास्त्रे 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 श्रीकृष्णार्जुनसंवादे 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 कर्मसन्न्यासयोगो नाम कर्मसन्न्यासयोगो नाम कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः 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 सुलदति वा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः सम्यक् अगेन् मस्तु अस्तु समापयामः वा आं भगिनि समय अस्तु लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधावियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति
ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादाः सर्वेभ्यः। ಧನ್ಯವಾದ ಭಗಿನಿ. ಧನ್ಯವಾದ ಸರ್ವೇಭ್ಯಃ. If you have any doubts, you can raise your hands. Regarding the shlokas, if you have any doubts, you can raise your hands. Otherwise, we can end the session. Okay. Usha Sundaram Bhagini. Yes. ಅದೇ ಮೇಡಮ್ ಹೇಳಿಕೊಟ್ರೆ ಭಗಿನಿ ಉಷಾ ಸುಂದರಂ ಭಗಿನಿ. ಭಗಿನಿ, ಕ್ಯಾನ್ ಯು ಹಿಯರ್ ಮೀ? ಸನ್ಯಾಸ ಹಗ್ ರೈಟ್, ಹಗ್ ಹೆಚ್ಚು ಬರ್ತಲ್ಲ ಅದು. ನನ್ನ ಅಲ್ಲಿ ಆವತ್ತು ಹೇಳಿಕೊಟ್ರಿ, ನಾ ಟ್ರೈ ಮಾಡ್ತೀನಿ. ಅದು ರೂಲ್ಸ್ ಗೊತ್ತಿದೆ, ಹೇಳೋ ಬರೋಲ್ಲ. ಸನ್ಯಾಸ ಹಗ್ ಬರುತ್ತಾ? ಸನ್ಯಾಸ ಹಕಾರ, ಸನ್ಯಾಸ ಹಗ್ ಹಗ್ ಸನ್ಯಾಸ ಬರ್ಬಾರ್ದು ಭಗಿನಿ. ಹ ಅಷ್ಟೇ ಹೇಳ್ಬೇಕು, ಅಷ್ಟೇ ಹೇಳ್ಬೇಕು. ಹಗ್ ಬರ್ಬಾರ್ದು. ಹಾಗಾನೆ ಹೇಳ್ತೀನಿ. ಇನ್ನೊಂದು ಅಕ್ಷರ ಒಂದಕ್ಕೆ ಜೊತೆಗೆ ಇನ್ನೊಂದು ಅಕ್ಷರ ಸೇರಿಸಬೇಡಿ. ಅಲ್ಲಿ ಒಂದೇ ಅಕ್ಷರ ಹೇಳಿ. ಹಕಾರ ಹೇಳ್ತೀರಲ್ವಾ, ಆ ಅರ್ಧ ಹ ಫುಲ್ ಹ ಬರತ್ತೆ. ಸೊ ಅರ್ಧ ಹ ಅಂದ್ರೆ ಹಲಂತ ಬರುತ್ತೆ. ಹಲಂತ ಅಂದ್ರೆ ಇಲ್ಲಿ ಎಂಡಿಗೆ ಹೀಗೆ ಒಂದು ಹೇಗೆ ಅಂದ್ರೆ ಅಲ್ಲ ಹೇಳುವಾಗ್ಲ ಇಲ್ಲಿ ನೋಡಿ, ಇದಕ್ಕೆ ಹಲಂತ ಹೇಳ್ತಾರೆ. ಇಲ್ಲಿ ನೋಡಿ, ಇದಕ್ಕೆ ಹಲಂತ. ಈ ಹಲಂತ ಹೇಳ್ಬೇಕು. ನೀವು ವ್ಯಂಜನ ಹೇಳ್ತೀರಲ್ವಾ ನೀವು, ಗ ಜ ಹೀಗೆ. ಸೊ ಇದು ಹ, ಅಲ್ಲಿ ಸನ್ಯಾಸ ಹಕಾರ ಅಷ್ಟೇ. ಹಗ್ ಹೆಂಗ ಬರುತ್ತೆ ಅದು? ಪ್ರಾಕ್ಟೀಸ್ ಮಾಡಿ ಬರತ್ತೆ. ಹೇಳಿ ಬನ್ನಿ ಮಾಲಿನಿ ಬಗ್ನಿ ಹೇಳಿ ಅಂತ ಹೇಳಿ ಅಷ್ಟೇ. இல்லம்மா சா ஃபுல்லா வந்துரும்ல. இல்ல சன்னியாச சா ஃபுல்லா வந்துருச்சு. இஹ் சொல்லணும், அவ்வளவுதான். சந்நியாச அதே சந்நியாச அதே சந்நியாச ಹೆಚ್ಚು மட்டும்தான் வரணும். அது சொல்லும் போது ஹக் அன்வருது, ஹக் கிடையாது. ஹிக் ஹிக் சந்நியாಸ ಇಹ್. ಸರಿ, ಟ್ರೈ ಮಾಡ್ತೇನೆ. ಆವತ್ತೇ ಹೇಳಿಕೊಟ್ರು ಮೇಡಮ್. ಕಾಂಕ್ಷನ್ ತಕ್ಕ ಕಾಂಕ್ಷ ದಗ್ ದಗ್ ತಗ್ ಕಾಂಕ್ಷಂತಹ ಹೇಳ್ತೀರಲ್ವಾ, ಸನ್ಯಾಸ ಹ ಹೇಳ್ತೀರಾ, ಗೆ ಸ್ಟಾಪ್ ಮಾಡ್ಕೊಳ್ಳೋದು. ಓಕೆ, ಟ್ರೈ ಮಾಡ್ತೀನಿ ಮೇಡಮ್. ಗೊತ್ತಿದೆ, ಹೇಳ್ಬೋದು, ಸರಿಯಾ ಬರಲ್ಲ. ಬರತ್ತೆ ಪ್ರಾಕ್ಟೀಸ್ ಮಾಡಿ. ಸರಿ ಭಗಿನಿ, ಆಯ್ತು. ಥ್ಯಾಂಕ್ ಯು. Anyone else who has any doubts can raise your hands. Astu samapayamah va bhagini. Ekanimisham bhagini. So now the class ends. You can all exit. Actually, we have something else to continue. Yes, Lakshmi Narayanan Mahodaya, you have any doubts? Okay. Yes, Mahodaya, you can ask your doubts now. No, nothing to do with shloka today.
Yes. Are you addressing any other questions about the things, because I have not completed regarding I have not completed the IPF3. Sorry, IPF2 rather, IPF2. Okay, and how do I go about next? I think there are 3 people in this group who are not done, I think. How do we go about next actually? Do I get permission so they to go will be allocating you. No, Mahodaya, they will be actually announcing for the IP last round, like the final chance. So then you can approach them, or if they don't announce, you can ask them for a session, for a slot. If you are more than 3 or 4 people, I think they will give you a slot. So you can finish off that, and then you can go for the next. Okay, now just remind her once again. She might have forgotten. Remind her once. Thank you. I think there is a lag in my network. It is going little slow. Revati Bhagini. மேடம் எனக்கு சாப்டர் 3 1 to 1 இது வேணும் மேடம். வாட்ஸ்அப் குரூப் லிங்க். அது எனக்கு தெரியாது. நீங்க காமாட்சி பகினிக்கு இல்லனா உங்க கிளாஸ்மேட்ஸ் யார் இருக்காங்க அவங்கள கேட்டு வாங்கிக்கணும். ஓகே, தேங்க் யூ. எனக்கு தெரியாது அது. ஓகே லக்ஷ்மி சார். தேங்க் யூ. ओके. उमा पाटिल भगिनी. नमस्ते भगिनी. एक्चुअली आपका भी संस्कृत का क्लास में मैंने वेटिंग करके मुझे अलाउ नहीं किया, तो मुझे लगता है स्टार्टिंग से मुझे लिंक नहीं मिल रहा था ना. हाँ, यही क्लास वाला लिंक में ही चलता है सब. वही सुन अम्मा वो नहीं बोल रही मैं. एक्चुअली मुझे ना स्टार्टिंग से मैंने ज्वाइन नहीं किया था, तो बीच में मेरा लिस्ट में नाम नहीं है बोल के बोला, तो मैं बोला कि एक नया लिंक आया था, उसमें मैंने वो मैम को बात किया, मतलब व्हाट्सएप किया, उनको ज्वाइन भी किया उन्होंने ग्रुप में, बट उनका सब क्वेश्चन पेपर मतलब 5-6 एग्जाम है उनके, तो इंग्लिश में है बोलते हैं. मुझे पूरा इंग्लिश नहीं आता, तो इसके लिए मैंने बोला कि संस्कृत हिंदी में थोड़ा रहेगा ना बीच में, मतलब पूरा प्योर इंग्लिश नहीं होगा, हिंदी रहेगा. तो ऐसा कोई क्लास रहेगा संस्कृत के लिए तो प्लीज आप मुझे अलाउ कीजिए. भगिनी श्रूयते वा? श्रूयते भगिनी. लक्ष्मी भगिनी श्रूयते वा? आम् श्रूयते. भवती न श्रुतवती वा? लक्ष्मी भगिनी श्रूयते वा? उनको नहीं सुनाई दे रहे, उनको नहीं सुनाई दे रहे शायद. उनका नेटवर्क, उनका नेटवर्क कम है. तस्य नेटवर्क प्रॉब्लम अस्ति इति मन्ये. आम् भगिनी, आम् भगिनी. अहं वदामि भगिनी, तस्य कृते अहं वदामि. चिन्ता मास्तु. धन्यवाद भगिनी, धन्यवाद भगिनी, अहं श्रुतवती भवत्याः. बहु इच्छा अस्मि